प्रार्थना करो कृपया। ॐ सहनाववतु सहनो भुनक्तु सहवीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम् श्री गुरुभ्यो नमः। हरि ओम् हरि ओम्, नमस्सर्वेभ्यः। तर्हि अस्माकं तारकविषयस्य अध्ययनम् अग्रे सारयाम। महोदय, अत्र एकः प्रश्नः अस्ति। कर्मणि प्रयोगे सूदेन तण्डुलः पच्यते इति वाक्ये कर्ता सूदेन इति कर्ता इति अत्र दत्तम्। किमर्थम् अत्र तृतीया भवति महोदय? अत्र एव खलु, सूदेन तण्डुलः पच्यते। तत् नवमे पृष्ठे तस्मात् पूर्वम् आरम्भं भवति सूदेन तण्डुलः। सत्यं, तर्हि अत्रापि चर्चयितुं शक्नुमः। सत्यं, सूदेन तण्डुलः पच्यते, अत्र किं भवति? ते इति तिङ्प्रत्ययः, ते तिङ्प्रत्ययः साक्षात् कर्म सूचयति, कर्मकारकं सूचयति। तर्हि सूदः इति तस्य कर्तृकारकं भवति। सूदः कः, अत्र पचनक्रियायाः आश्रयः कः इति प्रश्ने सति, पृष्टे सति, उत्तरं किं प्राप्नुमः? सूदः इत्येव। तर्हि सूदः, सूदस्य कर्तृकारकत्वं भवति। सत्यं, पर्यन्तं हा। तर्हि यतोहि अत्र तण्डुलस्य कर्मत्वं ते इति प्रत्ययेन सूचितः, तण्डुलस्य अन्यत् किमपि कारकत्वं, तण्डुलस्य कर्मकारकत्वं साक्षात् ते इति प्रत्ययेन एव उक्तः इति स्पष्टः। सूदस्य कर्तृकारकत्वं तु यदा वयं पचनक्रियायाः आश्रयः कः इत्येवं प्रश्नोत्तरस्वरूपेण प्राप्तुं शक्नुमः, सूदः इत्यस्य कर्तृकारकत्वं। तदनन्तरं कर्तृकरणयोः तृतीया इति सूत्रमस्ति, कर्तृकरणयोः तृतीया अत्रैव दत्तमस्ति प्रायः। कुत्र गतः? आम्, एतत्तु कारकविषयः अस्ति, अग्रे आगच्छति। कर्तृकरणयोः तृतीया इति तस्मात् कारणात् तस्य तृतीया भवति। अस्तु महोदय, तदेव प्रश्नः। कर्तृकारकस्य प्रथमा इति नास्ति। यथा एतावत् पर्यन्तम् अस्माकं चिन्तनमस्ति प्रथमा विभक्ति अस्ति तर्हि कर्तृपदमिति, तथा सूत्रं नास्ति। कर्तृकारकस्य प्रथमा विभक्तिः इति सूत्रं नास्ति इत्येव मुख्य सूक्ष्मविषयः। कस्मात् कारणात् तर्हि अत्र एतद् उदाहरणं द्रक्ष्यामः, सूदः तण्डुलं पचति। सूदः, अत्र पश्यन्तु, सूदः तण्डुलं पचति इति अस्ति चेत् सूदः इत्यस्य प्रथमा विभक्तिः केन कारणेन इति प्रश्नः भवति चेत् तस्य उत्तरं भिन्नमस्ति। कर्तृकारकम् अस्ति इत्यस्मात् कारणात् सूदः इत्यस्य प्रथमा विभक्तिः इति न। सः एव विषयः अद्य द्रक्ष्यामः। अत्र एतावत्पर्यन्तम् अस्माभिः पठितं खलु, एषः उपसंहारः इत्यत्रापि आगच्छति सः एव विषयः, अग्रे पठेम। कः वा पठति? भवती एव पठतु। एषः उपसंहारः अनभिहिताधिकारमूलकः एव प्रयोगः त्रिधा, कर्तरिप्रयोगः कर्मणि प्रयोगः भावे प्रयोगः चेति।
कर्तरि प्रयोगः कर्तृत्वे तिङ् कृतः वा प्रयोगः कर्मणि प्रयोगः कर्मार्थे तिङ् कृतः वा प्रयोगः भावे प्रयोगः भावार्थे तिङ् कृतः वा प्रयोगः अत्र कुत्र पठति भवती? एष उपसंहार अत्र यत् मया अत्र दर्शितमस्ति तत्र अस्ति वा? क्षम्यतां महोदय, अहं मम पुस्तकात् पठितवती, अस्तु परन्तु अस्तु तत्र प्रायः भवेत् तथैव अस्ति अत्र अपि, परन्तु पुस्तके किञ्चित् अधिकं भवति. अधिकमस्ति वा? अस्तु अस्तु. तर्हि कर्तृकर्मणि भावे प्रयोगविषये तत्र अधिकं निरूपणमस्ति, प्रायः अग्रे पठामि महोदय. कर्तरि प्रयोगः. अस्तु अस्तु, एतावत् पर्यन्तं किम् अस्ति तत्र, एकवारं भवती एव वदतु. त्रिविधाः प्रयोगः भवति कर्तरि कर्मणि भावे चेति. कर्तरि प्रयोगे कर्तृत्वे तिङ् प्रयोगः कृतः. तिङ्गः नास्ति वा अत्र? तिङ्गः तिङ्गः पुस्तके तिङ्गः अस्ति किल? आम्, तिङ्गः कृतः वा प्रयोगः. तिङ्गः कृतः, तर्हि तिङ्गः इत्युक्ते किम्? एकनिमिषं, मम समीपे पुस्तकमपि अस्ति, तत्र द्रक्ष्यामि, पश्यामि तत्र. हा, तिङ्गः इत्युक्ते किं तर्हि तत्र? तिङ् कर्तृ अत्र तिङ्गः कृतः प्रयोगः इत्युक्ते उदाहरणं पचति अस्ति चेत् तत्र तिङ् प्रत्ययः कृतः प्रयोगे. तिङ्गः इत्यस्य पदस्य किं रूपं, का विभक्तिः? प्रथमा वा? तिङ्गः कृतः प्रयोगः षष्टि. षष्टि, सत्यं षष्टि. कस्य प्रयोगः तिङ्गः प्रयोगः? मरुत् मरुतः, भवत् भवतः, तथा तिङ् प्रत्ययः. तिङ् प्रत्ययः तत्र अन्ते घकारः, हलन्तपदं तत्, तस्य षष्ठ्यन्तं रूपम् एकवचनं तिङ्गः, तिङ्गः प्रयोगः. तथैव कृत् प्रत्ययः, कृत् कृतः. स्पष्टं वा? महोदय, भवान् रू भागे अस्ति, ऊकार भागे गच्छतु. पुस्तके ऊ इति अस्ति, ऋ इति अस्ति, एष उपसंहारः. ऊ भागं गच्छतु. किमर्थम्? ऊकारात् पूर्वं. न न, अस्मिन् स्क्रीन् मध्ये यद् दृश्यते तत्र ऋ एष उपसंहारः इति अस्ति. सत्यम्? ऊकारभागमेव सा पठितवती. न न न न न, अत्रैव पठतु, पठति सा, किन्तु सा पुस्तके यद् दत्तमस्ति तत् पठन्ती अस्ति सा पुस्तके. अत्र यत्र पी डी एफ़् यत् अहं दर्शयन् अस्मि खलु, तत्र वाक्यद्वयमेव, किन्तु साक्षात् अस्माकं कारकपुस्तके तत्र तत्र इतोपि अन्यानि वाक्यानि सन्ति, तावदेव. अस्तु, स्पष्टं वा? तर्हि कर्तरीप्रयोगः इत्युक्ते किं? कर्तर्थे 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 एकस्मिन्नेव शब्दे रेफ त्रिवारम् आगच्छति. कर्तर्थे तिङ्गः कृतः वा प्रयोगः इत्युक्ते कर्तरीप्रयोगः इति लिखितम् अस्ति. अत्र लिखामि वा एकवारं यत् तत्र नास्ति तद्? दृश्यते खलु? आम्, कर्त्रर्थे तिङ्गः कृतः वा प्रयोगः, एतदेव खलु? तावदेव खलु,
सिंहः वा इति अस्ति। वा वा प्रयोगः आम् आम् वा प्रयोगः। एकनिमिषम्। त्रिकार्थ इत्यस्य कर्तरीप्रयोगे कर्तरीप्रयोगः इत्युक्ते तिङ्गः कृतः वा प्रयोगः यदि कर्त्रर्थे भवति तर्हि सः प्रयोगः कर्तरीप्रयोगः। तिङ्गः प्रयोगः इत्यस्य उदाहरणं किम्? पचति। उपयुज्य यानि वाक्यानि वदामः तानि तत्र तिङ् प्रयोगः, कृदन्तम् उपयुज्य वाक्यानि वदामः चेत् तत्र कृतः प्रयोगः। तर्हि पचति इति रूपमस्ति, अत्र ति इति तिङ् प्रत्ययः, तस्य प्रयोगः अत्र दृश्यते। तिङ्गः प्रयोगः अत्र अस्ति। कस्मिन् अर्थे अस्ति तिङ्गः प्रयोगः अत्र? कर्त्रर्थे अस्ति। कर्तृभावे कर्त्रर्थे अत्र तिङ्गः प्रयोगः। अत्र पश्यतु, पच्यते इति अस्ति चेत् अत्रापि तिङ्गः प्रयोगः अस्ति वा नास्ति? अस्ति अस्ति एव। ते इति अपि तिङ्गः एव प्रयोगः, किन्तु एषः अयं तिङ्गः प्रयोगः कर्मणि कर्मार्थे अस्ति, कर्मार्थे अस्ति, न तु कर्तृर्थे, कर्मार्थे। सत्यम्, अयं तिङ्गः प्रयोगः कर्मार्थे, किन्तु अयं तिङ्गः प्रयोगः कर्तृर्थे इति भेदः। सुलभ एव विषयः खलु। तथैव अत्र पश्यतु, तः इति अत्र तप्रत्ययान्तरूपम्। अत्र किं जातं? गम् धातुः तप्रत्ययः मिलित्वा गतः इति रूपं सिद्ध्यति। कर्मणि न न, अत्र विशेषः अस्ति, अत्र विशेषः अस्ति, गम् धातुः विशेषः अस्ति। यथा अहं वदामि खलु, रमेशः गतः, अतिरिक्त। हा, अत्र कृतः प्रयोगः कर्त्रर्थे अभवत्। यदि अहम् अन्यत् रूपं गमनम् इति चिन्तयामः, रमेशस्य गमनम्, अत्रापि किञ्चित् प्रत्ययः अत्र किमस्ति, अत्र उदाहरणमस्ति वा कर्मणि प्रयोगस्य? नास्ति नास्ति महोदय, सर्वदा कर्मणि इति नास्ति। न्यत् करोतु महोदय, किम् उदाहरणं? गमनमिति ल्युट् न्यत् करोतु, तर्हि उदाहरणं वदतु। अथवा न्यत्वा तव्यतनीय तादृशं किमपि करोतु। गन्तव्यम् इति चिन्तयामः, अस्तु, रमेशेन गन्तव्यं, ग्रामं गन्तव्यं। सत्यं सत्यं वक्तव्यं वक्तव्यम्, आम् वक्तव्यं। नो चेत् उदाहरणं, सुलभम् उदाहरणं, पुस्तकं पठितव्यं, पठनीयं, पठितव्यम् इति वयं जानीमः खलु। तर्हि अत्र किं भवति? पठितव्यम् इति कृतः प्रयोगः, तव्यत् प्रत्ययः। पठ धातुः तव्यत् प्रत्ययः, मध्ये इडागमः भूत्वा पठितव्यम् इति रूपं सिद्ध्यति। तर्हि अत्र किम् अभवत्? कृतः प्रयोगः कर्मार्थे अभवत्। स्पष्टम्? अत्र किम् अभवत्? कृतः प्रयोगे कर्तृर्थे अभवत्, उदाहरणार्थं रमेशः गतः। अत्र महोदय, परन्तु अत्र एवं केन केन उक्तं कर्म इति? तिङ् प्रत्ययः कृत् प्रत्ययेन तद्धितेन समासेन इति उक्तं सर्वदा नास्ति वा? सर्वदा नास्ति इत्युक्ते? न, अत्र पूर्वं कर्म यत्र भवति इति उक्तं, कर्म अनुक्तं चेत् कर्म अनुक्तं तत् केन
कथं भवति तिङन्त तिङ् प्रत्यये भवति कृत् प्रत्ययेन तद्धितेन समासेन आम् परन्तु भवान् अत्र कृत् गतः इति कृदन्तम् आम् कृदन्तं कर्म कर्म नास्ति कर्तृत्वं भवति इति भवान् उक्तवान् आम् अत्र अस्मिन् उदाहरणे कृत् प्रत्ययेन कर्ता उक्तमस्ति त प्रत्ययः विशेषप्रत्ययः कर्तरि अपि भवितुं शक्यते अस्तु आमां तावदेव अकर्मक अकर्मकधातु एतावत् चिन्तयतु कति कारकाणि सन्ति षट् कारकाणि खलु कर्ता कर्म करण सम्प्रदान अधिकरण अपादान इति षट् कारकाणि सत्यं तर्हि तिङ् कृत् तद्धित समस्तरूपं यत्र भवन्ति तानि पदानि कर्तृकारकं कर्मकारकं वा सूचयितुं शक्नोति उदाहरणार्थम् अहं वदामि सूदः तण्डुलं स्थाल्यां पात्रे पात्रे इति पच्यति स्थाल्याम् इत्यत्र किमर्थं स्थाल्याम् इति प्रश्नः अभवत् खलु सूदः तण्डुलं पात्रे पचति इति दृश्यामः अत्र पचति इति तिङन्तरूपं जानीमः ति इति तिङ्प्रत्ययः अत्र तिङ्गः प्रयोगः कर्त्रर्थे इत्युक्ते किं ति प्रत्ययः साक्षात् कर्ता सूचयति तावदेव नो चेत् अत्र पचति इत्यस्य स्थाने पच्यति इति अभवत् चेत् किं भवितुम् अर्हति सूदेन तण्डुलं पात्रे पच्यते तावदेव खलु तर्हि ते प्रत्ययेन कर्मकारकं सूचितं भवति तत्र तथैव तद्धितसमस्तपदम् पदानामपि तावदेव गतिः तेषाम् उदाहरणानि अनन्तरं द्रक्ष्यामः किन्तु अत्र आशयः कः अस्ति इत्युक्ते तिङ् कृत् तद्धित समस्तपदानि कर्तृकारकं कर्मकारकं वा सूचयन्ति अन्यानि कारकाणि न सूचयन्ति इत्येव विषयः इत्यपि चिन्तयन्तु इत्येव विषयः न इत्यपि सूक्ष्मविषयः अत्र पात्रे पचति इति प्रत्ययः कदापि अधिकरणं सूचयति वा तिङ्प्रत्ययः कर्तृकारकं नो चेत् कर्मकारकम् एव सूचयति खलु पचति अथवा पच्यते नो चेत् पक्तः पक्तव्यं किमपि रूपं भवतु कृत् तद्धित कृदन्ता कृदन्तरूपं नो चेत् तिङन्तरूपं कर्तृकारकं नो चेत् कर्मकारकम् एव सूचयन्ति अन्यानि कारकाणि कदापि न सूचयन्ति इति स्पष्टम् महोदय पक्वः इति विशेषणं किल तत्र निष्ठाप्रकृतः अस्तु अस्तु तस्य चिन्ता मास्तु इदानीम् अस्माकं तत्र दोषः भवेत् प्रायः किन्तु अस्माकं विषयः अस्ति तिङन्तरूपं कर्तृकारकं नो चेत् कर्मकारकम् एव सूचयति स्पष्टं वा तत् अपादानम् अधिकरणं सम्प्रदानं करणं वा न सूचयति स्पष्टं हा तर्हि अत्र किं विषयः अत्र आगत्य पुनरेकवारं द्रक्ष्यामः हा तर्हि कर्तरिप्रयोगः इत्यस्य कर्तरिप्रयोगः इत्युक्ते किम् अत्र तस्य व्याख्या कृता अस्ति खलु सुलभतया न तु सूत्ररूपेण किन्तु अस्माकं सौकर्यार्थम् अत्र उक्तमस्ति समीकरणरूपेण कर्तरीप्रयोगः इत्युक्ते किं तर्हि कर्त्रर्थे तिङ्गः कृतः वा प्रयोगः इति सुलभतया वयं ज्ञातुं शक्नुमः कस्य प्रयोगः भवति इति पृच्छामः तर्हि प्रश्नः अत्र पृच्छामः कर्तरीप्रयोगः इति अस्माभिः श्रुतं व्यवहृतं च खलु तर्हि कर्तरीप्रयोगः इत्युक्ते कस्य कर्तरीप्रयोगः एकं वाक्यमस्ति तत्र वयम् अहं पृच्छामि सुधा तण्डुलं पात्रे पचति इति
अहं पृच्छामि अत्र कर्तरी वा कर्मणि प्रयोगः इति पृच्छामि चेत् उत्तरं किम्? कर्तरी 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 प्रयोगः। तर्हि अहं कर्तरी तदनन्तरं प्रश्नः पृच्छामि, कर्तरी प्रयोगे कस्य? तिङ् प्रत्यति तिङ् तत्र तिङ्गः कर्त आम् सत्यम्, अत्र तिङ्गः कर्तृर्थे प्रयोगः अभवत्, तस्मात् कारणात् अत्र कर्तरीप्रयोगः दृश्यते इति वक्तुं शक्नुमः। स्पष्टम्? तर्हि सः विषयः कर्मणि प्रयोगः कदा वदामः? उच्यते प्रत्यय कर्म कर्मत्वं कर्म कर्मार्थे सूचयति कर्मार्थे कर्मार्थे तिङ्गः कृतः वा प्रयोगः प्रयोग तावदेव इति विषयः। तथैव भावे प्रयोगः किं? भावार्थे तिङ्गः कृतः सत्यं। भावे प्रयोग इत्युक्ते भावे प्रयोगः भावार्थे भावार्थे तिङ्गः कृतः वा प्रयोगः इत्येव विषयः। स्पष्टं? तर्हि तस्य विश्लेषणमस्ति, अग्रे पठेमः। भवती एव पठतु। कर्तरिप्रयोगः यदि तिङ् प्रत्ययेन कृत् प्रत्ययेन वा कर्ता अभिहितः भवति तदा कर्तृभूतात् प्रातिपदिकात् परा कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्तिः न प्रवर्तते तदा कर्तरिप्रयोगस्य सम्भवः यथा सूदः तण्डुलं पचति सूदः तण्डुलं पक्ववान् अत्र प्रथमवाक्ये ति प्रत्ययेन द्वितीयवाक्ये तवतु प्रत्ययेन च कर्ता अभिहितः अतः कर्तृभूतात् सूदात् न तृतीया कर्तुः अभिहितत्वे अपि सूदरूपप्रातिपदिकार्थस्य सद्भावात् प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण प्रथमा भवति। तर्हि प्रथमा सूद इत्यस्य पदस्य किमर्थं? तर्हि पुनरेकवारं वदामि, कर्तृर्थे प्रथमा विभक्तिः इति नास्ति। एतावत्पर्यन्तम् अस्माभिः प्रायः प्रारम्भिकस्तरे वा अनन्तरमपि यत् पठितं ज्ञातमस्ति, प्रायः कर्तरीप्रयोगे प्रथमाविभक्त्यन्तं रूपं कर्ता इति। तर्हि कर्तृर्थे प्रथमाविभक्तिः भवति इति प्रायः अस्माकं किं वदामि पठितवन्तः। आम्, अस्माकं तावद् ज्ञानं वा इम्प्लिसिट् नालेज् अस्ति तत्र, तत्र तावद् अस्माभिः अङ्गीकृतम् अस्ति कर्तृर्थे प्रथमा भवति इति, किन्तु सूत्रं तथा नास्ति। साक्षात् सूत्रं किमस्ति? कर्तृकरणयोः तृतीया। कर्तृर्थे यदि किमपि पदमस्ति चेत् तस्य प्रथमा इति न उक्तमस्ति सूत्रे, तृतीया विभक्तिः इति उक्तमस्ति। स्पष्टं? कर्तृकरणयोः तृतीया, कर्तृकारकस्य तृतीया विभक्तिः तथैव करणकारकस्य अपि तृतीया विभक्तिः भवति, द्वयोः अपि तृतीया इति सूत्रेण साक्षात् विहितः अस्ति। अत्र किं भवति? ति प्रत्ययेन प्रथमे उदाहरणे सूदः कर्तृभूतात् सूदः इति कर्तृकारकं, सूदस्य कर्तृकारकं भवति ति इति प्रत्ययेन एव। तर्हि किं भवति? तदनन्तरं सूदः इत्यस्य कर्तृभूता तृतीया इति इत्यस्य अवकाशः नास्ति। पुनरेकवारं वदामि, एष एव प्रायः क्लेशकरः विषयः, इतः परम् एतावत् किमपि नास्ति क्लेशकरः, अग्रिमाः विषयाः सुलभाः एव सन्ति। तर्हि अत्रैव पश्यन्तु एकवारम्, अत्र प्रथमवाक्ये ति प्रत्ययेन कर्ता अभिहितः इत्युक्ते कर्ता उक्तः, ति प्रत्ययेन प्रथमे वाक्ये कर्ता अभिहितः इत्युक्ते विहितः उक्तः, तस्मात् कारणात् कर्तृभूतात् सूदात् न तृतीया
इत्यस्य पुनरेकवारं कर्तृकारकत्वं कृत्वा तस्य पुनरेकवारं तृतीयविभक्तिः इत्यस्य आवश्यकता नास्ति। पूर्वस्यां कक्षायाम् उदाहरणम् आसीत् खलु, उदकं जलं च आनयतु इति। उदकम् उक्तं चेत् जलम् इति वदनस्य आवश्यकता नास्ति। कर्तृः अभिहितत्वे अपि सूदरूपप्रातिपदिकार्थस्य सद्भावात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण प्रथमा भवति इत्यस्य विषये अग्रे आगच्छति। अन्तिमस्य वाक्यस्य कः अर्थः इत्युक्ते, कर्तुः अभिहितत्वे अपि इत्युक्ते किम्? एकवारं वदामि, अस्य पुनर् स्पष्टीकरणम् अग्रिमे अध्याये एव भवति। अत्र ति प्रत्ययः किं वदति? अत्र कर्ता अस्ति अस्मिन् वाक्ये। कः कर्ता अस्ति? सूदः अस्ति। तर्हि सूदः अस्ति इत्यस्य इति स्पष्टं भवति, किन्तु सूदस्य वाक्ये प्रयोगं कुर्मः चेत् सूद इत्यस्य अर्थबोधनं तु भवेत् एव खलु वाक्ये। सूद इत्यस्य पदस्य किमपि अर्थः अस्ति, सूद इत्यस्य पदस्य तस्य प्रातिपदिकस्य किमपि अर्थः अस्ति। तत् प्रातिपदिकार्थसूचनार्थं तस्य वचनं, तस्य लिङ्गः इति सूचनार्थम् अत्र प्रथमाविभक्तिः भवति। केवलं प्रातिपदिकस्य कदापि वाक्ये उपयोगं न भवति। प्रातिपदिकार्थसूचनार्थं तस्य प्रथमा भवति अत्र, सः एव विषयः। अग्रे आगच्छति, अग्रिमे अध्याये एव साक्षात् अग्रे पठेम। तर्हि जेके महोदय पठतु अग्रिम। महोदय, द्वितीयं वाक्यस्य पक्ववान्। हा, अत्रापि किं भवति, सः एव विषयः। प्रथमे वाक्ये किम् अभवत्? ति प्रत्ययेन कर्ता अभिहितः। द्वितीये वाक्ये किम् अभवत्? अत्र तवतु प्रत्ययः। तवतु प्रत्ययः, हा, तवतु प्रत्ययः। तवतु प्रत्ययेन कर्ता अभिहितः, सः एव भेदः। द्वयोः वाक्ययोः प्रत्ययेन कर्ता अभिहितः। प्रथमे वाक्ये तिङ्गः कर्ता अभिहितः, द्वितीये वाक्ये कृतः कर्ता अभिहितः। प्रथमे वाक्ये तिङ् प्रत्ययेन कर्ता अभिहितः, तिङ्गा नाटु तिङ्गः। प्रथमे वाक्ये तिङ्गा कर्ता अभिहितः, द्वितीये वाक्ये कृता कर्ता अभिहितः। तिङ्गा इत्युक्ते किं? तिङ् प्रत्ययेन। स्पष्टं? तिङ् तस्य एकवचन तृतीयारूपं तृतीयन्तं रूपं किं? तिङ्गा। भवान् भवत् भवता। तर्हि प्रथमे वाक्ये तिङ्गा कर्ता अभिहितः, द्वितीये वाक्ये कृता कर्ता अभिहितः, सः एव भेदः। स्पष्टं वा? सरे माग्रे, किन्तु स्पष्टता नास्ति वा? अग्रे सरे महोदय। हा, तर्हि जे के महोदय पठतु अग्रे। कर्मणि प्रयोगः। यदि तङ् प्रत्ययेन कृत् प्रत्ययेन वा कर्म अभिहितं भवति तर्हि कर्मभूतात् प्रातिपदिकात् परा द्वितीया विभक्तिः न प्रवर्तते कर्मणि द्वितीया इति सूत्रेण। तदा कर्मणि प्रयोगस्य कर्मवाच्यस्य सम्भवः। यथा सूदेन तण्डुलः पच्यते, सूदेन तण्डुलः पक्वः। पच्यते कर्मं सूचयति, पक्वः अपि कर्मं सूचयति। कर्म कर्म इति नपुंसकलिङ्गपदं, द्वितीयान्तं रूपमपि कर्म एव। आम्, कर्म। अत्र प्रथमवाक्ये ते इति प्रत्ययेन, द्वितीयवाक्ये त प्रत्ययेन च कर्म अभिहितम्। अतः कर्मभूतात् तण्डुलात् न द्वितीय कर्मणः अभिहितत्वे अपि तण्डुलरूपप्रातिपदिकार्थस्य सद्भावात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण प्रथमा भवति। तर्हि अत्रापि सः एव विषयः।
कः भेदः इत्युक्ते प्रथमे वाक्ये ते प्रत्ययेन क्षम्यताम् अत्र ते प्रत्ययेन कर्म अभिहितः अभिहितम् ते प्रत्ययेन कर्म अभिहितं प्रथमे वाक्ये द्वितीये वाक्ये तो प्रत्ययेन कर्म अभिहितम् जानीमः तर्हि पुनरेकवारं तस्य एव पदस्य कर्मणि द्वितीया इति आवश्यकं नास्ति एतावत् चिन्तयन्तु किमर्थं कस्यापि पदस्य विभक्तिः करणीया तस्य मुख्यकारणमस्ति कारकत्वं सूचनाय कस्यापि पदस्य कारकत्वं सूचनाय तस्य विभक्तिः भवति प्रायेण उदाहरणार्थं पात्रे इति पदमस्ति चेत् तत्र सप्तमी विभक्तिः दृश्यते सप्तमी विभक्तिः किमर्थं तर्हि तत्र अधिकरणम् अधिकरणकारकम् अभवत् तस्मात् कारणात् सप्तमी विभक्तिः कृता इति रिवर्स् इञ्जिनियरिङ्ग् कर्तुं शक्नुमः स्पष्टम् अत्र एकवारं दर्शयामि प्रायः एतेन पात्रे पचति इति चिन्तयतु सूदः पात्रे पचति तर्हि अत्र पात्रे इति अत्र पात्रस्य कारकत्वं किम् अस्ति अधिकरणकारकत्वं कारकम् इति स्पष्टम् पात्रस्य अधिकरणकारकसंज्ञा अभवत् अत्र स्पष्टं तर्हि पात्रस्य अधिकरणकारकं केन सूचितमस्ति अस्मिन् वाक्ये अन्येन केनापि पदेन सूचितमस्ति वा पात्रे एव नास्ति खलु यत् यत् वाक्यं दृष्ट्वा वक्तुः का विवक्षा आसीत् इति चिन्तयित्वा वयम् एतस्य निर्धारणं कर्तुं शक्नुमः एतस्मिन् वाक्ये वक्तुः विवक्षा आसीत् पात्रस्य अधिकरणकारकम् इति स्पष्टं पचनक्रियायाः फलं तस्य आश्रयः पात्रम् इति सर्व अर्थबोधः अस्माकं कृतमस्ति अत्र पचनक्रियाया भवति तस्य पचनक्रियायाः व्यापारः अस्ति फलं च अस्ति तर्हि तत् यत् फलमस्ति तस्य फलस्य आश्रयः पात्रे भवतु इति कर्तुः वक्तुः विवक्षा अस्ति इति सर्वं ज्ञानम् अस्माभिः अवगतम् अस्ति स्पष्टं तर्हि अत्र वाक्ये साक्षात् अन्येन केनापि पदेन पात्रस्य अधिकरणकारकत्वं विहितम् अस्ति वा नास्ति प्रश्नः स्पष्टः वा पुनरेकवारं पृच्छामि एतस्मिन् वाक्ये पात्रस्य अधिकरणकारकत्वं केन सूचितमस्ति अन्येन केनापि पदेन सूचितमस्ति अथवा अत्र यानि पदानि सन्ति तेषां पदानाम् अर्थबोधनेन एव पात्रस्य अधिकरणकारकत्वं स्पष्टम् क्रियायाः आधारः अधिकपात्रः भवति तत्कारणात् पात्रस्य तत्र अधिकरणं कारक अधिकरणकारकं भवति पात्रशब्दस्य पात्रे शब्दस्य वा सत्यं पात्रस्य अधिकरणकारकत्वम् अत्र का क्रिया अभवत् एतद् ज्ञात्वा तस्यां क्रियायां किं किम् अभवत् तस्याः क्रियायाः व्यापारः कः फलं किं तत्र फलाश्रयः किम् अभवत् अत्र यः कोऽपि एतद् वाक्यं लिखितवान् तस्याः मनसि का विवक्षा आसीत् इति ज्ञात्वा वयं वक्तुं शक्नुमः अत्र पात्रस्य अधिकरणकारकत्वं स्पष्टं किन्तु सूदः इत्यस्य कर्तृकारकत्वं ति प्रत्ययेनैव उक्तः अस्ति पचति इति वाक्यमस्ति चेत् तत्र एव स्पष्टमस्ति अत्र कश्चन कर्ता अस्ति इति ति प्रत्ययः अत्र किञ्चित् अधिकरणमस्ति इति सूचयति वा न सूचयति
किन्तु पचति इत्यत्र ति प्रत्यय अत्र कश्चन कर्ता अस्ति इति निश्चयेन सूचयति। तस्मात् कारणात् इत्यस्य पुनरेकवारं कर्तृकारकत्वं तत्र स्थापयित्वा तस्य तृतीया विभक्तिः करणीया इति आवश्यकं नास्ति। केवलम् इत्यत्र ति प्रत्ययेन कर्ता सूचितः अस्ति, तस्य कर्तुः तस्य कर्तृकारकत्वस्य कर्तुः अत्र अत्र वक्तव्यमस्ति, सः कर्ता अत्र तस्य व्यक्तीकरणार्थम् एव तस्य यः कोऽपि प्रातिपदिकार्थ अस्ति तस्य अर्थस्य व्यक्तीकरणार्थमेव सूदः इति रूपं निर्मितमस्ति, न तु तस्य कर्तृकारकत्वार्थम्। तर्हि एकवारं पश्यामः चेत् ति प्रत्ययः साक्षात् कर्तृकारकं सूचयति, पात्रम् इत्यस्य अधिकरणं तु अन्येन केनापि पदेन न सूचितमस्ति, तस्मात् कारणात् पात्रम् इत्यस्य अधिकरणकारकत्वम् अस्ति, तस्मात् कारणात् तस्य सप्तमीविभक्ति, एतत् सर्वा प्रक्रिया अभवत्, सः एव विषयः। तर्हि अग्रे अग्रे पठामः, पुनः स्पष्टीकरणं भवति। हा, भावे प्रयोगः कः पठति अत्र? शैलजा महोदय पठतु। महोदय अत्र तङ् इति मुद्रणदोषः वा तिङ् प्रत्ययः वा? प्रथम तृतीय भागे भावे प्रयोगः यदि तङ् प्रत्ययेन पूर्वमपि पूर्वमपि अत्र द्वितीयभागे अपि अस्ति अस्ति वा मुद्रणदोषः? सत्यं सत्यं। हा, शैलजा महोदय पठतु। पेम्माराजु महोदय पठतु। भावे प्रयोगः यदि तिङ् प्रत्ययेन कृत् प्रत्ययेन वा भावः धात्वार्थः व्यापारः अभिहितः भवति न तु कर्ता, तदा कर्तृभूतात् प्रातिपदिकात् कर्तृकरणयोस्तुतीया कर्तृकरणयोस्तुतीया इति सूत्रेण विहिता तृतीया प्रवर्तते एव, यतो हि कर्ता अनभिहितः अत्र। एवञ्च भावे प्रयोगस्य सम्भवः यथा बालेन हस्यते बालेन हसितं हस्यते हसितं भावः। अत्र प्रथमवाक्ये ते इति प्रत्ययेन द्वितीयवाक्ये तु प्रत्ययेन च भावः अभिहितः, कर्ता तु केनापि न अभिहितः, अतः कर्तकरणयोस्तुतीया अनभिहिते कर्तरि करणे च तृतीया स्यात् इति सूत्रार्थः। इति सूत्रेण कर्तभूतात् बालात् तृतीया भवति। सः एव विषयः अत्र प्रायः पुनरेकवारं स्पष्टीकृतम् अस्ति। भावः इत्युक्ते किम्? तत्र केवलं धातोः व्यापारः एव सूचितमस्ति, धात्वर्थः व्यापारः इत्येव सूचितः भवति भावः इत्युक्ते। उदाहरणार्थं हस् धातुः, हस् धातोः किञ्चित् व्यापारः अस्ति, तत्र कर्म किमपि नास्ति खलु, किञ्चित् व्यापारः अस्ति, कश्चन भावः अस्ति इति प्रायः वयं वदामः। धात्वर्थः फलप्राप्तिः अस्ति वा? फलप्राप्तिः अस्ति वा? अस्य धातोः हसनक्रिया हसनक्रियानुगुणं तस्य तत्र अस्ति वा महोदय? तत्र फलं व्यापारं फलमस्ति, फलमिति वक्तुं शक्नुमः, किन्तु कर्म नास्ति, कर्म नास्ति, कर्म नास्ति। हसति हसति कर्म अस्ति किल, हस्यते हसनम् इति फलं वक्तुं शक्नुमः, तदनुकूलव्यापारः इति वक्तुं शक्नुमः, सत्यं। किन्तु तस्य केवलं भावः एव अस्ति, एव
हसन् अस्ति खलु. हस् धातोः केवलं भाव इत्युक्ते हसनस्य भावः एव तत्र, न तु किञ्चित् विशिष्टं कर्म इति. अकर्मकधातुः अत्र तस्य यदा भावे प्रयोगः भवति, बालकः हसति इति वदामः तत्र कर्ता अपि अस्ति, किन्तु हस्यते इति वदामः चेत् किं भवति तत्र? अकर्मक अकर्मकधातोः कर्मणि प्रयोगे किं भवति इति चिन्तयतु. बालकः हसति, बालः हसति इत्यत्र किं किं भवति? हस् धातोः फलमस्ति, तदनुकूलव्यापारः अपि अस्ति. हस् धातोः फलं तदनुकूलव्यापारः द्वयोः अपि आश्रयकः बालः एव. यदि फलं किं चिन्तयामः हस् धातोः, हसनम् इति फलं चिन्तयतु. हस् धातोः फलम् इति किं वक्तुं शक्नुमः? हसनम्. तदनुकूलव्यापारः, व्यापारः किं? तस्य मुखे किञ्चित् स्नायोः भिन्ना रचना भवति, तद्व्यापारः. तर्हि हसनं हसनकूलव्यापारः, द्वयोः आश्रयः बालः एव. अस्माभिः पूर्वं दृष्टमस्ति खलु अकर्मकधातूनां विशिष्टता किमस्ति. अकर्मकधातोः फलं फलानुकूलव्यापारः, द्वयोः आश्रयः एकस्मिन् एव स्थानम् अस्ति. स्मरन्ति वा सरे? पच् धातोः तथा नास्ति खलु. पच् धातोः फलं किमस्ति? विशदीकरणं. कुत्र भवति विशदीकरणं? तण्डुले भवति. व्यापारः कुत्र भवति? सूदे भवति. तस्मात् पच् धातुः सकर्मकधातुः. तर्हि अकर्मकधातूनां कर्मणि प्रयोगः यदा भवति तत्र किम्? तत्र केवलं भावः एव अस्ति. हस्यते, हस्यते इति चिन्तयतु, नो चेत् हसितं, हसितं, हस्यते. अत्र केवलं भाव एव स्पष्टीभवति, अत्र स्पष्टीभूतः केवलं भाव एव अभितः. हस्यते इत्यनेन कर्ता न अभितः, न तु कर्म. कर्मस्य तु अत्र किञ्चित् विषयः एव नास्ति. हस् धातोः कर्ता भवितुम् अर्हति, किन्तु अत्र कर्मणि प्रयोगे हस्यते इत्यनेन कर्ता अपि न अभितः इत्येव विषयः. तर्हि फलमपि नास्ति किल महोदय? तत्र कर्म अस्ति चेत् एव तत्र फलप्राप्तिः भवति. कर्म नास्ति चेत् तत्र कथं फलप्राप्तिः भवति? कर्म नास्ति चेत् फलप्राप्ति, फलस्य कर्मस्य तथा सम्बन्धं मा स्थापयतु. धातोः फलमस्ति, यदि तत् फलमपि कर्तरि एव भवति कर्तरिप्रयोगे, सः भिन्नविषयः. यथा बालकः हसति इत्यत्र हस् धातोः फलं हसनं, तत् फलमपि बाले एव भवति इत्येव विषयः. यदि तत् फलम् अन्यस्मिन् स्थाने भवति तर्हि हस् धातुः सकर्मक धातुः इति वक्तुं शक्नुमः, नास्ति. यत्र हस्यते इति उक्तं चेत् तत्र ते प्रत्ययेन कर्म न सूचितः, कर्म तु सूचितं नास्ति एव, कर्म अपि न सूचितः. तस्मात् कारणात् बालः इत्यस्य कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया भवति. हसितम् इति अस्ति, अन्यत् उदाहरणं पश्यन्तु. पठितम् इति अस्ति, चिन्तयतु. हसितम् इत्यस्य स्थाने पठितम् इति अस्ति चेत् पठितम् इति किं सूचयति? कर्ता वा कर्म वा किमपि सूचयति वा पठितं? भावः. न न न न पुस्तकं पठति. पठितम् इति पदम् अस्ति, हा, पठितम् इति पदम् अस्ति चेत् अत्र किम् अभवत्? पठ धातुः
बालकेन पुस्तकं पठितं. कः प्रत्ययः अत्र? क्त. प्रत्ययः नपुंसकलिङ्गरूपम् अत्र. सत्यं? तर्हि पठितम् इति क्त प्रत्ययान्तरूपम्. अत्र क्त इति कृत् प्रत्ययः. तेन प्रत्ययेन किं सूचितम् अत्र? कर्म. कर्म एव खलु. पठितम् इत्यनेन कर्म सूचितं भवति. कर्ता सूचितः, कर्ता न सूचितः अत्र. कर्म सूचितं पठितम् इत्यनेन. अत्र हसितम् इति अस्ति चेत् किं सूचितं भवति? कर्ता वा कर्म वा किमपि सूचितं भवति वा? न, भावः नास्ति, केवलं भावः एव सूचितः. स्पष्टम्? अत्र कर्म सूचितः, सूचितम्. एषः भेदः स्पष्टः वा? हसितम् इत्यत्र कर्ता कर्म किं सूचितं? केवलं भावः सूचितः इति. स्पष्टम्? प्रश्नः वा? अस्तु, तर्हि अत्र किं भवति? प्रथमवाक्ये भवती पठति, पूर्णं पठतु शैलजा महोदय अग्रे अपि. अत्र प्रथमवाक्ये ते इति प्रत्ययेन, द्वितीयवाक्ये ता प्रत्ययेन च भावः अभिहितः. कर्ता तु केनापि न अभिहितः. अतः कर्तकरणयोस्तृतीया अनभिहिते कर्तरीकरणे च तृतीया स्यात् इति सूत्रार्थः. इति सूत्रेण कर्तभूतात् बालात् तृतीया भवति. सत्यं, तावदेव. अत्र भावकारकम् इति भिन्नं किमपि नास्ति इत्यपि अत्र इत्यत्र चिन्तयतु. ते प्रत्ययेन अथवा अत्र तम् इत्यनेन भावः सूचितः. भावार्थे अन्यत् किमपि कारकं नास्ति. एतत् पदमेव साक्षात् भावः अपि सूचयति खलु, भावमपि सूचयति. हस्यते इत्यत्र हसनस्य यः भावः इत्यनेन एव सूचितः, एतेन पदेन एव, अनेन पदेन एव. भावकारकम् इति नास्ति. षड्कारकेषु भावकारकः इति कश्चन कश्चन किञ्चित् कारकं नास्ति. हस्यते हसितम् एते पदे किं कुरुतः? केवलं भावः ताभ्यां सूचितः अभवत्. तावदेव विषयः, तत्रैव समाप्तम्. अन्यानि यानि पदानि अत्र स्थापयामः, प्रत्येकस्य कारकं किम् अस्ति इति चिन्तयित्वा तत्कारकम् अनुसृत्य तस्य च तदनुगुणं विभक्तिरूपं भवति. सः एव विषयः. तर्हि अग्रे सरेम, इतोपि स्पष्टता भवति. अत्र किं विभक्तयः के इति अत्र उक्तमस्ति. तेषाम् अनुबन्धसहितप्रत्ययरूपं, प्रत्ययरूपाणि अत्र विहितानि. एतद् अस्माकं पूर्वं द्रष्टमस्ति किन्तु विस्तरेण न पठितम्. अनुबन्धसहितं नास्ति महोदय. किं सु अनुबन्धसहितं नास्ति किल अत्र? अत्र सु इत्यत्र प्रत्यय संज्ञा अक्षराणि न किल, अतः अनुबन्धसहितम् इति वक्तुं शक्नुमः खलु. अत्र सु इत्यत्र ऊ अस्ति खलु. सु इत्यत्र ऊ, जस् इत्यत्र ज, औट् इत्यत्र टकारः, शस् इत्यत्र षकारः, एते सर्वे अनुबन्धाः. किन्तु महोदय उकारः अनुनासिक उकारः एव अस्ति अत्र. अनुनासिक अनुनासिक स्थापनी अत्र सूम् इति. आम्, सत्यं. रामः इति भवति चेत् रामप्रातिपदिकं, तदनन्तरं सूम्, तत्र उकारस्य इत्संज्ञा उपदेशे अनुनासिक इत्यनेन. तर्हि अत्र अनुबन्धाः सन्ति एव, यद्यपि अत्र अनुनासिकचिह्नं न दृश्यते, अस्ति इति चिन्तयन्तु. तर्हि सू औ औ इत्यत्र नास्ति किमपि इति प्रत्ययः. जस् इत्यत्र तु ज इति. केन सूत्रेण? चुटु. सत्यं, चुटु इत्यनेन. अत्र
शक्व तद्धिति उत्तमम्। अत्र छुटु छुटु भवता टकार नास्ति, भ्याम किमपि नास्ति, भिस् संपूर्णं, गे अत्र अशक्व तद्धिति न आ आ, आ आदिर नीचुडवः गण आम सत्यम लशक उत्तद्दिते आदिर नीचुडवः सप्तमी एव आदिर नीचुडवः किम किम आदिर नीचुडवः न तत्रापि न अत्र ग अस्ति क ख ग ग ग ग अतः तर्हि एते किम् अस्ति सर्वे जानन्ति वा एते के प्रत्ययाः इति सुप् विभक्तिप्रत्ययाः सुबन्तानां विभक्तिप्रत्ययाः सुप्रत्ययानां सत्यं यथा तिङन्तानाम् अस्माभिः पठितमस्ति एते सर्वे सुप्रत्ययाः सुम् औ जस् रामः रामौ रामाः तत्र रामप्रातिपदिकं जस् प्रत्ययः तत्र जकारस्य लोपः तत्र रामः इत्यत्र राम अन्तिमस्य अकारस्य दीर्घत्वं भवति अन्येन सूत्रेण रामाः इति अत्र रामः राम शस् किन्तु अत्र सकारस्य स्थाने नकार आगच्छति रामान् भवति अत्र यदि वयं हलन्तप्रातिपदिकस्य चिन्तनं कुर्मः चेत् सुलभता भवति यथा सरित् सरितौ सरितः सरितं सरितौ सरितः सरिता टकारस्य लोपः सरिद्भ्यां सरिद्भिः अन्तिमस्य सकारस्य तु विसर्गः भवति ससजुषो होरुः तेन सूत्रेणैव सरिते सरिद्भ्यां सरिद्भ्यः अत्र सरितः सरिद्भ्यां सरिद्भ्यः सरितः सरितोः सरितां सरिति अत्र गकारस्य लोपः सरिति सरितोः सरित्सु स्पष्टम् अस्तु तर्हि अनेन किम् इति अत्र अग्रे सरेम अत्र सर्वं स्पष्टं भवति विभक्तीनां किम् इति विषयः अत्र आरम्भीकृतः तस्य आरम्भः अत्र तर्हि अग्रे स्मिता महोदया पठतु विभक्तिः विभक्तीनां प्रवृत्तौ कारकं प्राधान्यम् आवहति कारकसंज्ञा पुरस्कृत्य या विभक्तिः प्रवर्तते सा कारकविभक्तिः इति उच्यते यथा ग्रामं गच्छति अत्र द्वितीया कर्मकारकसंज्ञां पुरस्कृत्य प्रवृत्ता अतः एषा कारकविभक्तिः विभक्तीनां प्रवृत्तौ कारकं प्राधान्यम् आवहति इत्युक्ते प्रायः प्रामुख्येन विभक्तयः कस्मात् कारणात् भवन्ति इत्युक्ते कारकारणेन विभक्तिः भवति प्राधान्येन तर्हि प्राधान्येन विभक्तयः कारकबोधनार्थम् एव भवन्ति इत्येव विषयः कारकसंज्ञां पुरस्कृत्य या विभक्तिः प्रवर्तते सा कारकविभक्तिः उदाहरणार्थं ग्रामं गच्छति अत्र द्वितीया कर्मकारकसंज्ञां पुरस्कृत्य प्रवृत्ता ग्रामम् इति द्वितीया अतः एषा कारकविभक्तिः किमर्थम् अत्र यथा अस्माभिः पूर्वं दृष्टमस्ति अग्रे पठतु महोदय यत्र कारकत्वस्य न प्रसक्तिः तत्र परिगणितानां केषाञ्चन पदानाम् अर्थेन योगोऽपि विभक्तेः प्रवृत्तौ निमित्तं भवति यथा हरिं विना सुखं नास्ति अत्र विना इत्यस्य अर्थेन युक्तः हरिः विना इत्यस्य अर्थेन योगादेव हरिशब्दात् द्वितीया प्रवृत्ता अतः एषा उपपदविभक्तिः इति उच्यते स्पष्टं तर्हि अत्र कारकविषये नास्ति विना इति पदस्य योगेन एव हरि इत्यस्य द्वितीया प्रवृत्ता अत्र हरिशब्दात् विना इत्यस्य अर्थेन युक्तः हरिः
परिगणितानाम इत्युक्ते कन्सिडर्ड् आम् सराउंडिंग देम कन्सिडर्ड् परिगणितानाम केषाञ्चन पदानाम अर्थेन योगोपि विभक्तेः प्रवृत्तो निमित्तं भवति. लिमिटेड् इन् नंबर इति न वा महोदय? परिगणितानाम इत्युक्ते लिमिटेड् इन् नंबर इति न वा? न न न काउंटेड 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 बट काउंटेबल नंबर न तु अधिकम् इति इत्युक्ते न न तत् सीमितं तथा सर्वत्र नास्ति. उपसर्गानाम् अर्थभेदः बहुत्र दृश्यते. यत्र कारकत्वस्य कारकत्वस्य न प्रसक्तिः तत्र परिगणितानां केषाञ्चन पदानाम् अर्थेन योगोः योगः अपि विभक्तेः निमित्तं भवति. अत्र एव पश्यन्तु, अत्र कारकत्वस्य प्रसक्तिः नास्ति. हरिम् इत्यत्र कारकत्वस्य प्रसक्तिः नास्ति, किन्तु परिगणितानां केषाञ्चन पदानाम् इत्युक्ते अत्र विना इत्यस्य अर्थेन योगादेव हरिशब्दात् द्वितीया इत्येव. अतः अग्रे पठतु. प्रथमायाः प्रवृत्तौ निमित्तं प्रातिपदिकार्थः संबोधनञ्च यथा उच्चैः गृहं हे राम स्वस्वामिभावादि संबंधोपि विभक्तिप्रवृत्तौ निमित्तं यथा राज्ञः पुरुषः. अत्र राजपदात् षष्ठी श्रूयते. सा षष्ठी स्वस्वामिभावसम्बन्धं पुरस्कृत्य प्रवृत्ता. अत्र उदाहरणद्वयमस्ति. तर्हि अत्र विषयः प्रामुख्येन किं किं? विभक्तिः द्विधा, कारकविभक्तिः उपपदविभक्तिः इति. कारकविभक्तिः कारकसंज्ञां पुरस्कृत्य या विभक्तिः सा कारकविभक्तिः. उपपदविभक्तिः इत्युक्ते अन्येषां केषाञ्चन पदानां योगेन यथा यदा विभक्तिः भवति तस्य उपपदविभक्तिः इति संज्ञा कृता. प्रथमायाः प्रवृत्तो निमित्तं प्रातिपदिकार्थः सम्बोधनं च इति एकः विषयः. यथा उच्चैः गृहम्, अत्र उच्चैः प्रातिपदिकार्थः किमर्थम्? केवलं प्रायः उच्चैः इति प्रातिपदिकार्थसूचनाय, किन्तु गृहम् उच्चैः इत्यनेन गृहम् इत्यस्य किमर्थम् अन्वयः कृतः द्रक्ष्यामः. हा अत्र पश्यामि अहमपि. हे राम इत्यत्र तु किम् अभवत्? अत्र सम्बोधनम्. राम इत्यस्य अत्र का विभक्तिः? वाक्ये साक्षात् प्रातिपदिकरूपं कदापि न दृश्यते इति सर्वदा स्मर्तव्यम्. एषा अपि प्रथमा एव उच्यते. एतद् रूपमपि प्रथमान्तं रूपमेव इति उच्यते. सम्बोधनप्रथमा इति चिन्तयितुं शक्नुमः. सम्बोधनार्थे यत्र प्रथमा विभक्ति भवति तस्य अयम् एतद् रूपम् इति चिन्तयतु. यद्यपि अस्माभिः पूर्वं कोष्टके अष्टमा विभक्तिः सम्बोधनं, नो चेत् प्रथमा विभक्ति विभक्ति पङ्क्तौ पङ्क्तेः परं सम्बोधनम् इति प्रायः पूर्वं दृष्टम् आसीत्, तथा नास्ति. प्रथमा विभक्तिः सम्बोधनार्थे अपि प्रथमा भवति, तत्र सम्बोधनार्थे प्रथमा भवति, तत्र रूपं भिन्नमस्ति कुत्रचित्. एतदेव, सर्वत्र भिन्नमित्यपि नास्ति. यथा द्विवचने सम्बोधनप्रथमा नो चेत् प्रातिपदिकार्थप्रथमा द्वयोः अपि रूपं समानम्, खलु? यथा रामः रामौ रामाः, सम्बोधनार्थे किं वदामः? हे राम हे रामौ हे रामाः. हा, तर्हि तत्र द्विवचने बहुवचने रूपभेदः न दृश्यते. किमर्थम् इत्युक्ते द्वयोः अपि
कारणयोः प्रथमा एव, किन्तु केवलं एकवचने यत्र संबोधनार्थे प्रथमायाः प्रसक्तिः तत्र रूपभेदः इत्येव विषयः, इत्यपि नूतनविषयः खलु. संबोधनम् इति अष्टमा विभक्तिः नास्ति, संबोधनम् इत्यपि प्रथमायाः एव निमित्तम् अस्तु. तथैव अत्र स्वस्वामिभावादिसम्बन्धः अपि विभक्तिप्रवृत्तौ निमित्तं. स्वस्वामिभावादिसम्बन्धः इत्युक्ते किम्? अत्र पुरुषः, कस्य पुरुषः? राज्ञः पुरुषः, अम्बासडर् इति चिन्तयामः. अत्र राजपदात् षष्ठी श्रूयते, सा षष्ठी स्वस्वामिभावसम्बन्धं पुरस्कृत्य प्रवृत्ता. षष्ठी, षष्ठी इति कारकं नास्ति सम्बन्धस्य, किमर्थं नास्ति? तत्र क्रियायाः किमपि सम्बन्धः एव नास्ति खलु. राज्ञः पुरुषः गच्छति, कः गच्छति? पुरुषः. कस्य पुरुषः? राज्ञः पुरुषः. राज्ञः इत्यस्य गच्छति इत्यत्र गम् धातोः या गमनक्रिया, तया क्रियया कोऽपि सम्बन्धः नास्ति, साक्षात् सम्बन्धः नास्ति. अत्र किमर्थं षष्ठी श्रूयते इत्युक्ते भिन्नं तत्र निमित्तमस्ति, स्वस्वामिभावादिसम्बन्धः इति भिन्नं निमित्तं, तस्मात् कारणात् षष्ठी इति उपपदविभक्तेः अन्यत् उदाहरणम्. एतदेव चिन्तयन्तु. तर्हि मुख्यविषयकः विभक्तिः द्विधा, कारकविभक्तिः, उपपदविभक्तिः, एते द्विधा विभक्तौ. तर्हि अग्रे पठ, जे के महोदय पठतु. षष्ठी अपि उपपदविभक्तिः अत्र सर्वदा नास्ति वा? नास्ति, तत्रापि किञ्चित् विशेषः अस्ति, अग्रे आगच्छति. कारकविभक्तिः नास्ति. कारकं यद्यपि नास्ति, तत्रापि किञ्चित् विशेषः अस्ति, अग्रे आगच्छति, अध्यायः अस्ति तस्य विषये एव. कुत्रचित् कारकनिमित्ते अपि षष्ठी भवति, कुत्र भवति इति द्रक्ष्यामि. तर्हि सामान्यतः नास्ति इति विषयः. अग्रे जे के महोदय पठितवान्. कारकविभक्तयः द्वितीया, तृतीया, चतुर्थी, पञ्चमी, सप्तमी चेति पञ्च सन्ति. कृद्येके कर्तरि कर्मणि च प्रवर्तमाना, न तु सम्बन्धं पुरस्कृत्य प्रवर्तमाना. षष्ठी अपि श्लोकस्य पठने इत्यादौ कारकविभक्तिः एव. तृतीया विभक्तिः कर्तरि करणे च प्रवर्तते इति विशेषः. उपपदविभक्तयः अपि ताः एव द्वितीया, तृतीया, चतुर्थी, पञ्चमी, सप्तमी चेति. यथा कृष्णम् अभितः गावः, अक्षण्या काणः, सर्वेभ्यः स्वस्ति, कृष्णात् अन्यः अयं, मातरि साधुः इति. तर्हि कारकविभक्तयः के के सन्ति? अत्र षड् कारकाणि, किन्तु विभक्तयः, कारकविभक्तयः पञ्च इत्येव दत्तमस्ति. अत्र द्वितीया, तृतीया, चतुर्थी, पञ्चमी, सप्तमी, षष्ठी नास्ति अत्र दत्तं नास्ति. किन्तु अग्रिमे वाक्ये किम् उक्तमस्ति? कृद्योगे कर्तरि कर्मणि च प्रवर्तमाना, न तु सम्बन्धं पुरस्कृत्य प्रवर्तमाना. षष्ठी अपि कारकविभक्ति एव, यथा विद्यामहोदया इदानीमेव पृष्टवती खलु. अत्र उदाहरणं पश्यन्तु. श्लोकस्य पठनम्, अत्र किं भवति? पठनमिति कृत् प्रत्ययान्तरूपं, कृत् प्रत्ययान्तं पठनं, तत्र अनेन किञ्चित् कारकत्वं भवति. कस्य पठनं? श्लोकस्य पठनम् इत्यत्र पठनमित्यत्र क्रिया अस्ति. अत्र भेदः पश्यन्तु. राज्ञः पुरुषः, पुरुषः कस्य पुरुषः? राज्ञः पुरुषः. पुरुषः इत्यत्र
काचित क्रिया अस्ति वा नास्ति? नास्ति, नास्ति। हा, तर्हि अत्र कारकस्य विषये एव नास्ति, पठनम् इत्यत्र पठनक्रिया अस्ति। यद्यपि अत्र सम्बन्धः अस्ति इति वक्तुं शक्नुमः, किन्तु अत्र कारकत्वमपि अस्ति। पठनम् इत्यत्र क्रिया अस्ति तस्मात् कारणात्, तर्हि अत्रापि कारकविभक्तिः अपि अस्ति इति चिन्तयामः। तर्हि सर्वेषां कृदन्तानां विषये तादृशकारकत्वं कल्प्यते कल्पयते एव किल? सर्वेषाम् इति संस्कृतभाषायां कदापि किमपि न वक्तुं शक्नुमः। प्रायः 95% कृदन्तानां अस्ति इति कारकलतायाः स्यूतः अस्ति। कारकं नास्ति तत्र, किमर्थं नास्ति? स्यूतः, स्यूतः इत्यत्र कापि क्रिया नास्ति खलु। लतायाः स्यूतः इत्यत्र सम्बन्धः तु अस्ति, स्यूतः इत्यनेन काचित् क्रिया तत्र उक्ता अस्ति वा? नास्ति। सः कृदन्तमपि नास्ति किल? तत्र तु कृदन्तं नास्ति, सत्यम्। आम्, पठनम् इत्यत्र कृदन्तरूपं क्रिया अस्ति, धातोः कश्चन प्रत्ययः विहितः अस्ति अत्र, तस्मात् पठनम् इति पदम् उदेति उद्भवति, तत् क्रिया अस्ति। अत्र श्लोकस्य कारकविभक्तिः अस्ति, एतत् कारकविभक्तिः वदामः। प्रथमवाक्ये कारकविभक्तयः द्वितीया तृतीया, किमर्थं प्रथमा नास्ति महोदय? प्रथमा नास्ति, यतोहि केनचित् कारकेनापि प्रथमा न विहिता अस्ति। कर्तृकारकम् अस्ति चेत् का विभक्तिः भवति? सूत्रम् अग्रे आगच्छति। कर्तृकारकम् अस्ति चेत् तृतीया विभक्तिः विहिता अस्ति। कर्तृकरणयोः तृतीया, अनेन सूत्रेण कर्तृकारकम् अस्ति चेत् तृतीया भवति। केनापि कारकेण प्रथमा विभक्तिः इति सूत्रं नास्ति। कर्मणि द्वितीया अस्ति, करणम् अस्ति चेत् तृतीया, सम्प्रदानं चतुर्थी, अपादानं पञ्चमी, अधिकरणे सप्तमी, कर्तरी तृतीया एव, कर्तृकारकम् अस्ति चेत् तृतीया एव। प्रथमा विभक्तिः कारकत्वेन न भवति, प्रातिपदिकार्थं सूचनाय प्रथमा विभक्तिः भवति प्रायः, यथा अत्र दत्तमस्ति पूर्वं। सूदः तण्डुलं पचति इत्यत्र सूदस्य कर्तृकारकत्वं, सूदस्य कर्तृत्वं पचति इत्यनेनैव विहितमस्ति इत्येव अस्माभिः दृष्टं खलु पूर्वमपि, सः एव विषयः अत्रापि। सूदः कर्ता अस्ति, तस्मात् कारणात् तस्य प्रथमा विभक्तिः इति न। तत्र सूदस्य कर्तृत्वं पचति इत्यनेन एव विहितमस्ति। तर्हि सूदः इत्यस्य यः प्रातिपदिकार्थः अस्ति सः अर्थः स्पष्टीभवतु इत्यस्मात् कारणात् सूदः इति प्रथमाविभक्त्यन्तं रूपं। तर्हि प्रातिपदिकार्थं, प्रातिपदिकार्थः इति निमित्तम् एतत् सूत्रम् अत्र स्थापयामः वा? प्रातिपदिकार्थ लिङ्गपरिमाण वचनामात्रे प्रथमा, सत्यं। प्रातिपदिकार्थ लिङ्गपरिमाण वचनमात्रे प्रथमा इति सूत्रं, तत्र कर्त्रर्थे प्रथमा इति नास्ति, स एव विषयः। देट् इस् द ओन्ली ट्रिकि पार्ट् इन् दिस् होल् कोर्स्। सर्वं ट्रिकि एव, एव्रिथिङ्ग् इस् ट्रिकि, बाकी एव्रिथिङ्ग् इस् सिम्पल्। कर्मणि द्वितीया वेरि सिम्पल् महोदय, हि स्टार्ट्स् वित् कर्ता एक्साम्पल् एण्ड् देन् हि मेक्स् अ यू टर्न् एण्ड् सेस् तृतीया। I'm just joking, okay? Right. अस्तु, तर्हि अग्रे पठेम। कः पठन् अस्ति? जे के महोदय खलु? अहं पठामि, पठतु कृपया। कर्म, कर्म प्रवचनीयः इति काचित्, एतत् सर्वं पठितवान् वा? आमाम्, अत्र अन्यत् किमस्ति? तृतीयविभक्तिः कर्तरी,
करणे च प्रवर्तते, कर्तकरणयोः तृतीया. अतः षट् कारकाणि कारकविभक्तयः पञ्च एव इति कथं सङ्गच्छति इति शङ्कायाः नवसरः. षट् कारकाणि किन्तु पञ्चकारकविभक्तयः इति किम् इति प्रश्नः भवितुम् अर्हति खलु. कारकविभक्तयः पञ्च किन्तु कारकाणि षट् इति प्रश्नः अस्ति चेत् समाधानं किम्? कर्तृकरणयोः तृतीया इत्येव समाधानं. कर्तृकारकस्य करणकारकस्य च तृतीया, कर्मणः द्वितीया, सम्प्रदानस्य चतुर्थी, अपादानस्य पञ्चमी, अधिकरणस्य सप्तमी. सर्वेषां परिगणना अभवत् खलु अत्रैव. तावदेव. उपपदविभक्तया अपि ताः एव द्वितीया, तृतीया, चतुर्थी, पञ्चमी, सप्तमी च इति पञ्च भवन्ति उपपदविभक्तया अपि. यथा कृष्णम् अभितः गावः, अत्र किम् अभवत्? द्वितीया उपपदविभक्ति. सत्यम्, अभितः इति पदम् अस्ति, तस्मात् कारणात् कृष्णम्. अक्ष्णा काणः, काणः इत्युक्ते किं? द्रष्टुं न शक्नोति. सत्यं, काणः. अन्येषाम् अन्यासु भाषासु अपि प्रायः भवेत् एतत् पदम्. इति भाषायां परमाणुः किञ्चित् बृहत् अस्ति वा? द्व्यणुकं द्व्यणुकम् अंधा, cannot see, blind. आँखों से अंधा है. आँखों से अंधा, that's it. आँखों से अंधा, अक्षणा काण है, आँखों से अंधा. तृतीया. तृतीया. तर्हि अत्र करणम् अस्ति वा? नास्ति. नास्ति. हाँ, तर्हि अन्यत् किमपि उपपद विभक्ति अत्र केवलेन अन्येन पदेन इत्येव न, अन्यानि अपि कारणानि सन्ति. सर्वेभ्यः स्वस्ति, अत्र स्वस्ति पदम् अस्ति चेत् सर्वेभ्यः इति उपपदविभक्तिनियमः. सूत्रमस्ति कृष्णात् अन्यः अयम्, अत्र अन्यः इत्यस्मात् कारणात् कृष्णात् इत्यस्य पञ्चमी. मातरी साधुः इत्यस्य अर्थः अहं विस्मृतवान् किन्तु सप्तमी अत्र अर्थबोधः अग्रे आगच्छति. अभितः इत्युक्ते सराउंडिंग. सराउंडिंग, आई थिंक सराउंडिंग. अभितः इत्युक्ते टू साइड्स किल, उभयतः, अभितः पुरतः, पृष्ठतः, परितः. परितः इति सराउंडिंग. सराउंडिंग परितः. अभितः अभितः उभयतः वा? न न, प्रायः परितः इत्येव अर्थेन इति मम चिन्तनम् अस्ति. तर्हि पश्यन्तु यदि अभितः अभितः एंटायरली ऑन ऑल साइड्स अत्र अस्ति. On all sides. On both sides is also there. On both sides eva adhikam aham drishtavati. All sides. All sides. All sides. Something of that nature. Abhitaha mama smaranam to asit paritaha ityasya samanarthakam. Paritaha samanarthakam. Tarhi agre kaha patati? Who has? Yubi mahadaya. कर्म प्रवचनीयः इति काचित् संज्ञा, सा संज्ञा अपि द्वितीयायाः, पञ्चम्याः, सप्तम्याः च प्रवृत्तौ निमित्तं भवति. यथा वृक्षं प्रति विद्योतते विद्युत् हिमालयात् प्रति भूवि रामः इति. अत्र प्रति प्रति इति पदमस्ति. प्रति इति कर्मप्रवचनीयः इति काचित् संज्ञा अस्ति. सा संज्ञा केषाञ्चन उपसर्गानां भवति, यथा प्रति, अधि, आ, एते उपसर्गाः. तेषां कर्मप्रवचनीयाः इति संज्ञा अस्ति. तेन किं भवति, तत्रापि
विभक्तिनिमित्तं भवति. उदाहरणार्थम् अत्र विद्युत् इत्युक्ते किं? लैटिङ्ग् खलु, लैट्निङ्ग्, लैट्निङ्ग्. तर्हि विद्युत् विद्योतते इत्युक्ते शैन्स्. कुत्र विद्योतते विद्युत्? प्रकाशति इति चिन्तयतु, विद्युत् प्रकाशते. कुत्र प्रकाशते इति प्रश्नः अस्ति चेत् वृक्षं प्रति, मीनिङ्ग् यु केन् पायिण्ट् टु अ ट्री, तं वृक्षं प्रच्छतु, विद्युत् वृक्षं प्रति प्रकाशते. तर्हि प्रति इति पदमस्ति, तस्मात् कारणात् वृक्षस्य द्वितीयविभक्तिः. अत्र वृक्षः कर्मकारकत्वं नास्ति, स्पष्टं? तथैव आ हिमालयात्, अधि भुवि रामः इति, एतेषाम् उदाहरणानि अपि सन्ति अग्रे. तर्हि तदपि उपपदविभक्तिनिमित्तम् इत्येव चिन्तयतु. हा, तत्र एतस्य समाप्तिः कुर्मः, निमिषत्रयमेव अस्ति. शैलजा महोदय पठतु अग्रे. शैलजा भी. पाणिनेः अयं क्रमः, आदौ अपादानादिकारकसंज्ञा विदत्ते ध्रुवमपाये पादानम्, प्रथमाध्याये चतुर्थबाहे पादे षड्विंशतितमसूत्रम् इत्यादिना सूत्रेण प्रथमाध्याये चतुर्थपादे. ततो विभक्तिं विदत्ते कर्मणि द्वितीया इत्यादिना सूत्रेण द्वितीयाध्याये तृतीयपादे. तत्रैव उपपदविभक्तिं षष्टिविभक्तिञ्च विदत्ते. प्रथमाविभक्तिं प्रातिपदिकार्थं पुरस्कृत्य विदत्ते यां एतां प्रथमां षष्टिशेषे इति सूत्रात् प्राक् प्राह. एवञ्च किं भवति अत्र कारकविषयः पूर्वम् आगच्छति, अपादानादिकारकसंज्ञां प्रथमाध्याये आगच्छति. सः भिन्नः विषयः, अष्टाध्यायामपि भिन्ने स्थाने कारकविषयविधायकसूत्राणि तत्र दत्तानि. विभक्तिविधायकसूत्राणि द्वितीयोऽध्याये आगच्छति. तेन किं स्पष्टं भवति? कारकस्य विभक्तेः सम्बन्धो तु अस्ति, किन्तु एतौ विषयौ भिन्नौ. कारकविषयः आम्, कारकविषयः भिन्नः, अष्टाध्याय्यां पूर्वम् आगच्छति. विभक्तिविषयः भिन्नः अस्ति, सः द्वितीयोऽध्याये आगच्छति. बह्व्यः विभक्तयः कारकम् अनुसृत्य भवन्ति, तर्हि कारकविभक्तिः इति एकः प्रकारः. अन्यानि अपि निमित्तानि सन्ति येभ्यः विभक्तयः भवन्ति, ते उपपदविभक्तयः. तर्हि तेषामपि अत्र विधानम् अस्ति इत्येव मुख्यविषयः. सूत्रस्य सङ्ख्यायाः विषये इदानीमेव चिन्ता मास्तु. षष्टि अपि उपपदविभक्त्या विदत्ते. सत्यं, षष्ठीशेषे इति सूत्रात् प्राक् तत्र आगच्छति. सत्यं. अन्तिमं वाक्यं पठतु महोदय. एवञ्च आदौ कारकं निश्चेतव्यं, ततो विभक्तिः विधेया इत्येषः क्रमः कारकविभक्तौ इति ज्ञेयम्. हा, तर्हि कारकविषयस्य आरम्भिककक्षायामेव अहम् उक्तवान्, मुख्यविषयः अस्माभिः किं ज्ञातव्यं. यद्यपि एतावत्पर्यन्तम् अस्माकम् एतत् अवगमनमस्ति विभक्तिः कारकम् इत्येषां न कश्चन विशेषभेदः, विभक्तिः एव कारकत्वमपि सूचयति, प्रथमाविभक्तिः अस्ति चेत् कर्तृकारकत्वं सूचयति इति अस्माभिः अवगन्तव्यम् अस्ति पूर्वं, किन्तु तत्र तथा नास्ति. आदौ कारकं निश्चेतव्यं, ततः विभक्तिः विधेयः इति एषः क्रमः इत्येव मुख्यविषयः. तर्हि अत्र एतत् स्पष्टमस्ति चेत्, हा, तथा च विभक्तेः प्रवृत्तौ एतानि निमित्तानि, कारकम्, उपपदं, प्रातिपदिकार्थः, स्वस्वामीभावादिसम्बन्धः, कर्मप्रवचनीयः, एतानि भिन्नानि निमित्तानि. तर्हि एतेषां दीर्घतया अग्रे पठनं कुर्मः. तर्हि अग्रिमायां कक्षायाम् आरभ्य प्रथमा विभक्तिः इति लघु एव अध्ययः, केवलं पुटद्वयं तत्र. तस्मात् परं कर्म द्वितीयविभक्तेः निरूपणमस्ति. द्रक्ष्यामः.
अस्तु, तर्हि अत्र स्थगयामः. कश्चन प्रश्नः? सर्वैः पठितं वा अद्य? केनचित् न पठितम्? अस्तु, स्थगयामः अत्र. तर्हि तर्हि अन्तिमां प्रार्थनां करोतु. कः करोति? शैलजा महोदय करोति वा? ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. ॐ नमस्सर्वेभ्यः. पुनर्मिलामः. धन्यवादः. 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 धन्यवादः.